श्री कल्पक गणेश पंचरत्नस्तवः श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्ट कल्पद्रुमः नृत्तानंद मदोत्कटो गणपतिः संरक्षता द्वो निशाम दूर्वास प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्यो व्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्येयः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणी गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजित पाद पद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्य सर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपा पाङ्गावलोकान्नरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम् श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्ट कल्पद्रुमः नृत्तानंद मदोत्कटो गणपतिः संरक्षता द्वो निशाम दूर्वास प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्यो व्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन्
दत्वा तत्तदभीष्टवरगमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम्। अस्माकं पुरतश्च कास्तु भगवान् श्रीकल्पकाख्योग्रणीः गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः। वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परम्। दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः। वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजितपादपद्मयुगलं पाशच्छिदं प्राणिनां। दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्यसर्वार्थदम्। ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत्। श्रीमत्कल्पककुञ्जरानन् कृपा पाङ्गावलोकान्नरः। यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः। कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम्। श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब्गोपुरा धोभागस्थित चारु सद्यवसतिर्भक्तेष्टकल्पद्रुमः। नृत्तानन्दमदोत्कटो गणपतिः संरक्षतादो निशं। दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्रोव्ययः। श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकं प्राणिनां। इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम्। आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता। देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवरगमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम्। अस्माकं पुरतश्च कास्तु भगवान् श्रीकल्पकाख्योग्रणीः गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः। वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परम्। दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः। वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजितपादपद्मयुगलं पाशच्छिदं प्राणिनां। दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्यसर्वार्थदम्। ओमापत्यमिमं स्तवं प्रतिदिनं
प्रातर निशाम यह पठेत। श्रीमत कल्पक कुंजरानन कृपा पांगावलोकान्नर। यम यम कामयते चतम तमखिलं प्राप्नोति निर्विघ्नतः। कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थ सिद्धि प्रद। श्रीमत्तिल्ववने सभेश सदन प्रत्यक्क कुब्गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्टकल्पद्रुमः। नृत्तानंद मदोत्कटो गणपतिः संरक्षतादो निशाम। दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्योऽव्ययः। श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां। इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम्। आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन्। नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता। देवानृत्य दिदृक्षया पशुपतेरभ्यागतान् कामिनः। शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन्। दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः। निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम्। अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्योग्रणी। गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः। वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं। दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः। वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू। देवः पूजित पाद पद्मयुगलं पाशच्छिदं प्राणिनां। दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये। स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्यसर्वार्थदम्। ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत्। श्रीमत्कल्पककुञ्जरानन कृपा पांगावलोकान्नरः। यम यम कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः। कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थ सिद्धि प्रद। श्रीमत्तिल्ववने सभेश सदन प्रत्यक्क कुब्गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्टकल्पद्रुमः। नृत्तानन्द मदोत्कटो गणपतिः संरक्षतादो निशाम। दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्योऽव्ययः। श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां। इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम्। आयान्तं निशिमस्करीन्द्रमपि यो
दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्रितं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणीः गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजितपादपद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्यसर्वार्थदम् ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन् कृपा पाङ्गावलोकान्नरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम् श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब् गोपुरा धोभागस्थित चारु सद्यवसतिर्भक्तेष्टकल्पद्रुमः नृत्तानन्दमदोत्कटो गणपतिः संरक्षतादो निशं दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्योव्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकं प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्रितं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणीः गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू
देव है पूजित पाद पद्म युगलम पाशच्छिदं प्राणिनां दंता दीन पिषड भुजे सुदधतं वांछा प्रदत्वाप्तये स्वाभ्यरणाश्रयिकाम धेनुमनिषं श्रीमुख्य सर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपा पांगावलोकान्नरः यम यम कामयते च तम तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थ सिद्धि प्रदं श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब्गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्टकल्पद्रुमः नृत्तानन्द मदोत्कटो गणपतिः संरक्षतादो निशं दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्योऽव्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकं प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्य दिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्येयः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्योग्रणी गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजित पाद पद्मयुगलम् पाशच्छिदं प्राणिनां दंता दीन पिषड भुजे सुदधतं वांछा प्रदत्वाप्तये स्वाभ्यरणाश्रयिकाम धेनुमनिषं श्रीमुख्य सर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपा पांगावलोकान्नरः यम यम कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम् श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब्गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्टकल्पद्रुमः नृत्तानन्द मदोत्कटो गणपतिः संरक्षतादो निशम् दूर्वासः प्रमुखाखिलर्षि विनुतः
सर्वेश्वरोऽग्र्यो व्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्म नो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणीहि गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवम् कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजितपादपद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्य सर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन् कृपा पाङ्गावलोकान्नरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम् श्रीमत्तिल्ववने सभेश सदन प्रत्यक्ककुब् गोपुरा धोभागस्थित चारु सद्यवसतिर्भक्तेष्टकल्पद्रुमः नृत्तानन्दमदोत्कटो गणपतिः संरक्षतादो निशं दूर्वासः प्रमुखाखिलर्षिविनुतः सर्वेश्वरोऽग्र्यो व्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्म नो गणपतिः कल्पद्रुकपोवता देवानृत्य त्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्ये यः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणीहि गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः
वाचम यच्छतु निश्चलं श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनी सात्मजः वंदे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजित पाद पद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीन पिषडभुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयिकामधेनुमनिशं श्रीमुख्यसर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपा पांगावलोकान्नरः यम यम कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदं श्रीमत्तिल्ववने सभेशसदन प्रत्यक्ककुब्गोपुरा धोभागस्थितचारु सद्यवसतिर्भक्तेष्टकल्पद्रुमः नृत्तानन्दमदोत्कटो गणपतिः संरक्षतादो निशं दूर्वासः प्रमुखाखिलर्षिविनुतः सर्वेश्वरोऽग्र्योऽव्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकं प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्येयः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्योग्रणी गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलं श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनी सात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजित पाद पद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीन पिषडभुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयिकामधेनुमनिशं श्रीमुख्यसर्वार्थदं ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपा पांगावलोकान्नरः यम यम कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदं श्रीमत्तिल्ववने सभेशसदन प्रत्यक्ष
त्यक्ककुब गोपुरा धोभागस्थित चारु सद्यवसतिर् भक्तेष्ट कल्पद्रुमः नृत्तानंद मदोत्कटो गणपतिः संरक्षता द्वो निशाम दूर्वासः प्रमुखाखिलर्षि विनुतः सर्वेश्वरोऽग्र्यो व्ययः श्रीमत्तिल्लवनाभिधं पुरवरं शुल्लाऊकां प्राणिनां इत्याहुरमुनयः किलेति नितरां ज्ञातुं च तत् सत्यताम् आयान्तं निशिमस्करीन्द्रमपि यो दूर्वाससं प्रीणयन् नृत्तं दर्शयति स्मनो गणपतिः कल्पद्रुकपोवता देवानृत्यदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्धृतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्येयः शिवकामिनाथ तनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाख्यो गृणीः गोविन्दादिसुरार्चितो मृतरस प्राप्त्यै गजेन्द्राननः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवराश्च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तिल्वभू देवः पूजितपादपद्मयुगलम् पाशच्छिदं प्राणिनां दन्तादीनपि षड्भुजे सुदधतं वाञ्छाप्रदत्वाप्तये स्वाभ्यरणाश्रयि कामधेनुमनिशं श्रीमुख्यसर्वार्थदम् ओमापत्यमिमं स्तवं प्रतिदिनं प्रातरनिशं यः पठेत् श्रीमत्कल्पककुञ्जरानन् कृपा पाङ्गावलोकान्नरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च तथान्तिमे वयसि तत् सर्वार्थसिद्धिप्रदम्।